अथ दत्तप्रणतिः यस्मिन्नोतं प्रोतमशेषं जगदेतत् यज्जं यत्स्थं चान्ते यस्मिन् लयमेति वाचागम्यं वेदनरूपं त्रिगुणेशं दत्तात्रेयं तं हृदि सन्तं प्रणतोऽस्मि। प्रादुर्भूतं ह्यत्रितपः किं जगदर्थे किं यनसूया पातिव्रत्यं फलितं तत् मूर्तातीतं जातं यजमेनं दत्तात्रेयं तं हृदि सन्तं प्रणतोऽस्मि। अग्निर्यद्दत्तं तृणमेकं न शशाक दग्धुं वायुर्युत्थापयितुं स्वबलेन ज्ञातुं चेन्द्रविरोचनप्रमुखः प्रज्ञानं दत्तात्रेयं तं हृदि सन्तं प्रणतोऽस्मि। एकोऽहं स्यां बहुविति भूतोऽनेको यो भक्ताधीनो भावनरूपो गुरुराद्यः यन्निश्वसितं शास्त्रमखण्डं निगमादि दत्तात्रेयं तं हृदि सन्तं प्रणतोऽस्मि। कान्तं कारुण्याब्धिमकामं कमनीयं दान्तं देवेड्यं दम्भारिं दकदाभं शान्तं सर्वेशं शमरूपं शफराक्षं दत्तात्रेयं तं हृदि सन्तं प्रणतोऽस्मि। अग्निश्चैको यत्प्रतिकाष्ठे विविधः स्यात् यद्वच्चाम्बः पात्रविभेदे बहुरूपं तद्वत्तद्रूपमरूपं विभुमेकं दत्तात्रेयं तं हृदि सन्तं प्रणतोऽस्मि। यद्भासारविचन्द्रमसौ तौ भास्वन्तौ यं भासयितुं नो शक्तौ तौ स्वबलेन यं भान्तं ह्यनुभाति समस्तं तडिदादि दत्तात्रेयं तं हृदि सन्तं प्रणतोऽस्मि। यत्सत्ताकं प्राणिति सर्वं प्राणादि श्रोत्रं शब्दं वृणुते मनुते मन आदि एकं नानायं कवयन्ति ज्ञविशेषा दत्तात्रेयं तं हृदि सन्तं प्रणतोऽस्मि। दूरे चान्तिक एष सुगुप्तः सर्वान्तः नित्यः शुद्धः साक्ष्यगुणोऽपि गुणमेति भक्तेच्छापरिपूर्त्यर्थमजोह्यविनाशे दत्तात्रेयं तं हृदि सन्तं प्रणतोऽस्मि। दृष्ट्वा लोकान् शोकनिमग्नान् करुणाप्तो बद्ध्वा सेतुं ज्ञानमयं यश्चिरजीवी निन्ये नन्दं नतसन्नार्तान् दिग्वस्त्रो दत्तात्रेयं तं हृदि सन्तं प्रणतोऽस्मि। निस्त्रैगुण्यः संसृतिभङ्गो निस्सङ्गो बालोन्मत्तपिशाचसुवेशो बहुरङ्गः लीलारूपमरूपो धृत्वा बहुरेमे दत्तात्रेयं तं हृदि सन्तं प्रणतोऽस्मि। वासोहीनो वासयतीदं सकलं यो ह्यन्तर्बाह्यं व्याप्यैकपदे ह्यवशिष्टः आत्मा रामो वनविश्रामो वरवर्णी दत्तात्रेयं तं हृदि सन्तं प्रणतोऽस्मि।
वर्णावर्णातीतसुवर्णस्त्वतिवर्णो धर्माधर्मातीतसुधर्मस्त्वतिधर्मा कर्मा कर्मातीतसुकर्मा यः कर्ता दत्तात्रेयं तं हृदि सन्तं प्रणतोऽस्मि त्यागी भोगी जटिलो मुण्डी यो भिक्षुः शिक्षार्थं कुरुते मितभैक्ष्यं मध्याह्ने यं ह्यवधूतं नो जानीते हतभाग्यो दत्तात्रेयं तं हृदि सन्तं प्रणतोऽस्मि हंसं तमसः पारं सारं नृभवस्य कालं कालातीतमतीतं विभवस्य गोकुक्कुरसमदृष्टिं दृष्टिं दृष्टिः दत्तात्रेयं तं हृदि सन्तं प्रणतोऽस्मि अन्तर्यामी यो बहिरास्ते गुरुरूपो विष्णुब्रह्म सदाशिवरूपो बहुरूपः दानादित्रितयं यच्छिक्षात्वकहन्त्री दत्तात्रेयं तं हृदि सन्तं प्रणतोऽस्मि यं ज्ञात्वान्यज्ञातव्यं नो भुवि किञ्चित् यं दृष्ट्वान्यद्द्रष्टव्यं नो यद्वर्ज्यं दृश्यातीतं दृश्यविहीनं दृगरूपं दत्तात्रेयं तं हृदि सन्तं प्रणतोऽस्मि शुद्धं बुद्धमनन्तं निश्चलमनवद्यं ज्ञेयं ध्येयं ज्ञेयमजस्रं सम्राजं शब्दामेयं शब्दस्फोटं सन्मात्रं दत्तात्रेयं तं हृदि सन्तं प्रणतोऽस्मि भावातीतं भावितभक्तं भवदावं वन्द्यं वादविवर्जितवेद्यं वनिवर्ज्यं स्त्रीपुंभेदविहीनमभेदं सुखरूपं दत्तात्रेयं तं हृदि सन्तं प्रणतोऽस्मि जागरस्वप्नसुषुप्तिविहीनो यो नित्य भक्तार्तिघ्नो जागर्तीह प्रत्यक्षं बाह्याभ्यन्तरपूर्णवरेण्यो वरकीर्ति दत्तात्रेयं तं हृदि सन्तं प्रणतोऽस्मि ईशं तिष्ये तारकमाद्यं तत्पददं देहे देहातीतमभेद्यं भक्तेष्टम् आदावन्ते ह्येकमभङ्गवरं रङ्गं दत्तात्रेयं तं हृदि सन्तं प्रणतोऽस्मि दत्तात्रेयं तं हृदि सन्तं प्रणतोऽस्मि